हरिः ॐ मा ॐ भूः ॐ भुवः ॐ स्वः। ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुदते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। दयानस्तन्वा शन्तमया गिरिशन्ताभिचाकशीः। जामिकुङ्गिरिशन्तहस्ते बिभर्घ्यस्तवे शिवाङ्गिरित्रतां गुरुमाहि पुंसीः गुरुखञ्जगत। शिवेन वचसा त्वा गिरिशाच्च वदामसि यथा नः सर्वमिज्जगदयक्ष्मागुं सुमना असत। अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिघक। अहिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असोजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः। सहस्रशो वैखा गुंहेड ईमहे। असोजो वसर्पतिर्नीलग्रीवो विलोहितः। उतैनं गोपा अदृश्यन् नुदहार्जः। सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्ज्याम। जाश्च ते हस्त इखवः पराता भगवो वप। विजन्धनुः कपर्दिनो विशल्यो बाणवा उत। अनेशन्नस्य जा इखव आभुरस्य निखङ्गदी। जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परिते धन्वनो। हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे अस्मन्निधेहितं मा। अवतत्य धनुष्ट्वगुं सहस्राक्षशते खुदे। निशीर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः। प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुधिमानो। गोकुमानो अश्वे खुरीरिखः मानो वीरान् रुद्रभामिनो। वधीरः विक्मन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः। पशूनां पतये नमो नमः। शक्तिं
कुञ्जराय द्विखि मते पथीनां पतये नमो नमो हरिकेशाय भवितिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायोखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोखाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनानां पतये नमो नमो निखङ्गिणे ककुभायस्ते नानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नमः उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो स्यद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो
नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरखीयसे च नमो वृद्धाय च सवृधे च नमो ज्ञाय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्विप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशु खेणाय च शूरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च हुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो वाद्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रीवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्ज्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः
षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवज्याय च नमः दिगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम ईरिण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च येज्याय च नमो हृदज्याय च निवेख्याय च नमः काट्याय च गौरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुरमाणाय च भिघ्नते च नम आकिदते च प्रखिदते च नम इक्कृद्भ्यो धानुष्कृद्भ्यश्च वो नमो नमो वः किरीकेभ्यो देवानागुंहृदयेभ्यो नमो विचिन्नतकेभ्यो नमो विक्षीणतकेभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां माभिर्मारुं मोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरा महीमतीः यथाशमसद्विपदे चतुष्पदे विश्वं पुष्टं रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजीतयानु मृडजीवसे परिणो रुद्रस्य हेतिर्वृणत्तु परित्वेखस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुक्वमीढ्वस्तो कायतनयाय मृड मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयोन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रशो भावोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असंख्याता सहस्राणि जे रुद्र अधिभूम्याम् तेखागुंसहस्रयोजने वधन्वा नितन्मसि अस्मिन् महत्यार्णवेन्तरिक्षे भवा अधि तेखागुंसहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाः शितिकण्ठा दिवगुं रुद्रा उपश्रिताः तेखागुंसहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अघः क्षमाचराः तेखागुंसहस्रयोजने वधन्वा नितन्मसि जे वृक्षेषु षट्पिञ्जरा नीलग्रीवा विलोहिताः तेखागुंसहस्रयोजने वधन्वा नितन्मसि जे भूतानामधिपतयो
विशिखासः कपर्दिनः तेखा गुणसहस्रयोजनेव धन्वा नितन्मसि जेपथां पथि रक्षय ऐलवृदा आयुर्जुधः तेखा गुणसहस्रयोजनेव धन्वा नितन्मसि जेतीर्थानि प्रचरन्ति श्रीका हस्तान्निखङ्गिणः तेखा गुणसहस्रयोजनेव धन्वा नितन्मसि जेनेखु विविद्यन्ति पात्रे कुपिबतो जनान्न तेखा गुणसहस्रयोजनेव धन्वा नितन्मसि ज एतावन्तश्च भूया गुणसश्च दिशो रुद्रावितस्थिरे तेखा गुणसहस्रयोजनेव धन्वा नितन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जेखां वर्खमिखवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो यश्च नोद्वेष्टितमेखान् जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखां वातैखवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो यश्च नोद्वेष्टितमेखान् जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखां मन्नमिखवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो यश्च नोद्वेष्टितमेखान् जम्भे दद्मः हरिः ॐ ॐ स्वः ॐ भुवः ॐ भूः